गणेशपुराणं क्रीडाखण्ड एकोनचत्वारिंशोऽध्यायः। शिवस्य काश्यप्रयाणम्। मुनिरुवाच ततस्तु वरगर्वेण शिवलब्धेन दैत्यराट् न ममर्ष निजात्मानं मोहित केवलं तु सः। येष पृथिवीं जेतुं हयारूढो भवत्पुरा निबद्धकेशहस्तस्तु विलसत्कर्णकुण्डलः असिहस्तो धनुष्पाणिर्निषङ्गद्वेषोभितः रत्नमुक्तामणिमयीं बिभ्रन्मालामहधनाम् कस्तूरितिलको दिव्ये वस्त्रच्छन्न सुकञ्चुकः ताम्बूलविलसद्वक्त्रः प्रकृतिद्वये संयुतः याभ्यां स्वभुजवीर्येण जितावीरा अनेकशः उभयो पार्श्वयोस्तस्य यौ गच्छेत्ताम्बलान्विता चतुरङ्गं तु तत्सैन्यं पृथिवीविजयोद्यतम् रजसाच्छादयद्व्योम विस्तीर्णं जलधेरिव यो यो वीरो भवेत्स्फीतस्तं तमेवाजयच्च सः तत आदाय रत्नानि द्रव्याणि च सहस्रशः आस्थापयत्स तत्स्थाने स्वीयानाप्तान् महाबलान् नानाधिकारे बलवान् वशे कृत्वा केलान् नृपः ये चाशस्त्राखरान् स्थाप्य तमेव शरणं ययुः अत्यन्तं भीरवो ये तु त्यक्त्वा राज्यमपि पलन् दूतैरेव वशे चक्रतानपीठं दुरासद एवं भूमण्डलं जित्वा शक्रं जेतुमि येषसः ससैन्य सहसा प्रायान् नगरीं शक्रपालिताम् ज्ञात्वा वरस्य सामर्थ्यं तस्य दुष्टस्य देवराट् पलाय च गुहां यातः समर स कुटुम्बकः तस्मिन्नेव क्षणे विष्णुः स्थानात् क्षीराब्धिमायया अङ्के लक्ष्म्या शिरस्ताप्य शेते स्म मधुसूदनः त्यक्त्वा कैलासशिखरं काशीं यातस्तु शोलभृत् तेनैव साकमगमात् चतुरश्चतुराननः यो यो याति पदं त्यक्त्वा तत्र तत्र स दैत्यराट् स्थापयत् येव बलिनं निजं दूतं सुहृत्तमम् एवं निर्जित्य विबुधान् दर्पेणैव महाबलः कैवर्तकाणां विषये न्यवसद्भस्मके पुरे मुकुन्दपुरमित्येव ख्यातं लोकेषु सर्वतः यस्मिन् भस्मासुरो राजा पूर्वमासीत् बलान्वितः शङ्करेण वरो यस्मै दत्तम् आश्चर्यकारकः स मरिष्यति मूर्ध्नि त्वं यस्य हस्तं प्रदास्यसि एवं दत्तवरो दैत्यो दुष्टभाव प्रचोदितः परीक्षार्थं वरस्यात् वरदातुस्तु मस्तके करं दातुं ययो दुष्टः पपालगिरिजापतिः स दृष्टश्चक्रहस्तेन विष्णुना प्रभविष्णुना
सुन्दरं मोहिनीरूपं धृत्वा यातस्तदन्तिकम् उवाच मम वाक्ये चेत् स्थास्यसि त्वं नरोत्तमा अङ्गनाहं तदा ते स्यां हर्षादोमिति सोऽब्रवीत् नृत्यति स्म तदा सा तु तद्वाक्यात् स ननर्तः सा यथा दर्शयद्भावं सोऽपि दर्शयते तथा तया स्थाप्ये स्वशिरसि हस्तस्तेनापि तत्क्षणात् भस्मसात् अभवद्दैत्यो दुष्टचेष्टितमन्तकृत् मुकुन्दोऽपि स्थितस्तत्र तन्नाम्ना पप्रथिपुरम् अनुष्ठानवतां नॄणां सद्य परमसिद्धिदम् सा मोहिनी सर्वकामान् ददाति भक्तितो नॄणां तत्र स्थित्वा त्रिभुवनं शास्ति गर्वादुरासदः उवाच मन्त्रिणो गर्वात् कथं त्रिभुवनं मया आक्रान्तं स्वप्रतापेन जयातासुरवैरिणः ततोमात्य समुचोस्ते विमुक्तं न जितं त्वया दशमं खण्डमिति तत्तुल्यं नास्ति कुत्रचित् यत्रात्ते शङ्करः सर्वसुरैरपि च सेव्यते न निजं यत्पुरं यावत् तावत् ते पौरुषं वृथा इति तद्वाक्यमाकर्ण्य मुदं लेभे रणप्रियः उवाच तान् सद्य एव यामि तां वै ससैनिकः विमानवरमास्थाय क्षणाद्यातः स काशिकां प्रविष्टमात्रे दैत्येन्द्रे हाहाकारपुरे भवत् तत्र ये विबोधा आसन् सर्वे चान्तर्दधुस्तदा शिवस्तु निजभक्तत्वात् न चुकोपात्त किञ्चन दत्तं राज्यं कियत्कालम् इत्युक्त्वा परिवारवान् केदारक्षेत्रमगमन् मुनयोऽपि पलायिताः जैगीषव्यं विना सर्वे क्षेत्रसन्न्यासिनं शुभे ततो भभञ्जमूर्तिं स मोहाविष्टो दुरासदः प्रासादान्महतो भक्त्वा ममुदे ज्ञानदुर्बलः कोऽपि चेत् स्मरते देवं तं ताड्य कुरुते बहिः न स्वाहा न वषट्कारः स्वधाकारो न च क्वचित् न वेदाध्ययनं क्वापि न शास्त्राध्ययनं क्वचित् न पुराणं देवपूजा न व्रतं न प्रदक्षिणाः दुरासदे दुष्टमतो तत्र राज्यं प्रशासति कर्ममार्गे विलुप्ते तु धर्मोऽपि लयमायया नष्टे धर्मे सुराकीर्ते आसन् सर्वे बुभुक्षिताः नष्टे धर्मे सुराकीर्ते आसन् सर्वे बुभुक्षिताः इति श्रीगणेशपुराणे क्रीडाखण्डे बालचरिते दुरासदोपाख्यानं नाम 49 अध्यायः।